श्री स्वामी श्रीस्वामीसमर्थ श्रीरुणहरगणेशस्तोत्रं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदैवे परिसेव्यमानं सिद्ध्यर्थयूतं तं प्रणमामि देवं सृष्टार्दो ब्रह्मणा सम्यक् पूजितफलसिद्धये सदैव पुत्रः ऋणनाशं करोतु मे त्रिपुर से वधत् पूर्व शंभुना सामगर्चिता सद पावतीशं कौ हिण्यक्यपवादीना वधारे विष्णुनाचिता सदै पार्वतीपुत्र ऋणनाश कौत मे महिष्च वधे दिव्या करो प्रपूजिता सद पार्वतीपुत्रुणनाशक वधा पूर्व कुमार प्रपूजि पार्वती पुत्र मृणनाशम करो तो मे भास्कर गणों शो ही पुछित विसत्ते सदैव पार्वती पुत्रं रुणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रं रुणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रां मृणनाशं करोतु मे इदं तुरुणहरं स्तोत्रं तिभृताद्रीनाशनम् एकवारे पठे नित्यं वर्षमेकं समाहितं दारिद्र्यं दारुणं तत्त्वा कुबेर समतां व्रजतः इति श्रीऋणहर गणेशस्तोत्रं भगवान् गणेशसमर्पयामि शुभं भवतु